ग्रीक् पुराणकथा रूपधरस्य प्रवासः। रूपधरस्य पुत्रः धीरमतिः पितरम् अधिकृत्य विषयस्य सङ्ग्रहार्थं कैलासनगरं गतवान्। मरणार्थम् उपायं रचयित्वा प्रतीक्षमाणेभ्यः दुष्टेभ्यः आत्मानं रक्षन् सः वराहपालकस्य गृहं गतवान्। तत्र पिता रूपधरः तेन दृष्टः। ततः उभौ मिलित्वा शत्रुसंहारार्थम् उपायं चिन्तितवन्तौ। शत्रुसंहारार्थं धीरमतिना किं किं करणीयम् इति विस्तारेण उक्तवान् रूपधरः। तदनन्तरं प्रातः उत्थाय धीरमतिः नगरम् उद्दिश्य प्रयाणम् आरब्धवान्। प्रस्थानसमये सः वराहपालकम् उक्तवान्, आर्य, माता उत्कण्ठया मां प्रतीक्ष्यते, अतः अहम् इदानीम् इतः प्रस्थितः। भिक्षया उदरपूरणम् एतस्य वृद्धस्य वृत्तिः, अतः एषः नगरं यदि आगच्छेत् तर्हि एव वरं भवेत्। नगरे भिक्षाप्राप्तिः न क्लेशकरी इति। सत्यं वत्स, अहम् अपि अत्र स्थातुं न इच्छामि। यः भिक्षां याचते तस्य कथं स्वगृह-परगृहभेदः? भवान् गच्छतु तावत्। अहम् अग्निपार्श्वे उपविश्य शरीरे औष्णम् उत्पाद्य आतपोदयानन्तरम् एतेन सह प्रस्थाय नगरं प्राप्स्यामि। पश्यतु, एतानि मम वस्त्राणि छिन्नानि सन्ति। शैत्यबाधातः मम रक्षणे सर्वथा असमर्थानि एतानि, अतः आतपप्रसारानन्तरम् एव मम प्रयाणस्य आरम्भः भविष्यति इति धीरमतिम् उक्तवान् वृद्धवेषधारी रूपधरः। धीरमतिः मम गृहे वसतां दुष्टानां संहारार्थं यत् युद्धं प्रचलेत् तत् कीदृशं भवेत् इत्येवं चिन्तयन् आसीत्। प्रयाणसमये गृहं प्राप्य सः शूलम् एकत्र स्थापयित्वा अन्तः गतवान्। दास्यः दासाः च तं दृष्ट्वा अतीव आनन्दम् अनुभूतवन्तः। अत्रान्तरे अट्टात् आगच्छन्ती पद्ममुखी पुत्रं दृष्टवती। आनन्दातिरेकेण वत्स इति वदन्ती अधः आगता सा पुत्रं प्रीत्या दृढम् आलिङ्ग्य, आगतः खलु भवान्? भवतः पुनर्दर्शनं भवेत् वा न वा इति चिन्तयन्त्याः मम मनः चिन्ताकुलम् आसीत्। पितुः वार्तां ज्ञातुमिच्छन् भवान् मामपि अनुक्त्वा कैलासप्रति गतवान्। किं कापि वार्ता ज्ञाता इति पृष्टवती। अम्ब, मया अनुक्त्वा गतम् इति तु सत्यम् एव, किन्तु इदानीं सकुशलं प्रत्यागतवान् अस्मि एव खलु। अतः अलं खेदनेन पितुः विषये यत् ज्ञातं तत् अनन्तरं वदिष्यामि। प्रकृतं भवती स्नात्वा इष्टसिद्धिनिमित्तं भगवदाराधनं करोतु। अत्रान्तरे अहं नगरस्य अन्तर्भागं गत्वा आगमिष्यामि। कैलासतः प्रन्यागमनसमये मया सह कश्चन अतिथिः अपि आगतः अस्ति। तस्य सत्कारादिविषयम् अपि चिन्तयतु भवती इति उक्तवान् धीरमतिः। सः अतिथिः कश्चन कालज्ञानी आसीत्। यदा धीरमतिः कैलासतः प्रस्थितः तदा सः उक्तवान् आसीत् यत् माम् अपि नौकायां नयतु इति। आर्द्रहृदयः धीरमतिः तम् आत्मना सह आनीतवान् आसीत्। मध्ये मार्गं धीरमतिः यदा वराहपालकवसतिं गतवान् तदा सः कालज्ञानी नाविकैः सह एतत् नगरं प्राप्तवान् आसीत्। पद्ममुखी स्नानं समाप्य शुभ्रवस्त्राणि धृत्वा शत्रुसंहारः निर्विघ्नं यथा प्रचलेत् तथा वरेण अनुगृह्णातु इति भगवन्तं भक्त्या प्रार्थितवती आसीत्। तत्समये धीरमतिः भवनात् निर्गत्य शूलायुधं गृहीत्वा प्रियेण शुनकेन सह प्रस्थाय नगरं प्रविष्टवान्। तत्समये तं दृष्टवन्तः ते दुष्टाः तं परितः स्थित्वा
कृत्रिमस्नेहं प्रदर्शयन्तः तस्य योगक्षेमादिकं विचारितवन्तः। किन्तु तेषाम् अन्तरङ्गे तु द्वेषाग्निः ज्वलति स्म एव। धीरमतिः विनयेन एव व्यवहरन् अल्पे एव काले तेभ्यः विमोचनं प्राप्य मित्राणां पितुः अभिमानिनां च समीपं गतवान्। तैः पृष्टानां प्रश्नानाम् उत्तरं यथायोग्यं दत्तवान्। अनन्तरं नाविकनायकः अतिथिना सह तत्र आगतवान्। सः धीरमतिम् उक्तवान्, आर्य, प्रतापेन दत्तानि उपायनानि मम गृहे सन्ति। सेवकानां द्वारा तानि आनाययतु भवान् इति। मम गृहे स्थिताः ते दुष्टाः कदा मम मुण्डं रुण्डात् पृथक् कृतवन्ति इत्येव मम न ज्ञायते। एवं स्थिते गृहं प्रति तेषाम् उपायनानां नयनेन किं प्रयोजनम्? किं जानता अपि मया तानि दुष्टाधीनानि करणीयानि। सद्यः तानि वस्तूनि भवतः गृहे एव भवन्तु। यदा अहं पीडितः मुक्तः भविष्यामि तदा भवान् एव तानि मम गृहं प्रापयतु इति सूचितवान् धीरमतिः। अनन्तरं सः अतिथिना सह स्वगृहं गतवान्। स्वगृहप्रकोष्ठे रत्नकम्बलानि प्रसारितानि आसन्। तत्र अतिथिम् उपवेश्य पानीयं दत्तवान् धीरमतिः। स्नानादीनाम् अनन्तरं धरणार्थम् उत्तमानि वस्त्राणि अपि दत्तवान्। ततः उभौ अपि भोजनार्थम् उपविष्टवन्तौ। तयोः भोजनसमये पद्ममुखी स्तम्भम् आलम्ब्य अभिमुखम् उपविश्य तन्तुनिर्माणे उद्युक्ता अभवत्। भोजनानन्तरं सा पुत्रम् उक्तवती, वत्स, दुष्टानाम् आगमनात् पूर्वम् एव पितुः वार्तां मां श्रावयतु तावत् इति। मया आदौ कैलासं प्रति गतम्। तत्र नवद्योतस्य मेलनं कृतम्। सः तत्पुत्राः च मां प्रेम्णा आदरेण च स्वागतीकृत्य सत्कृतवन्तः। किन्तु ते पितुः विषयं किञ्चिदपि न जानन्ति। ततः अहं नवद्योतपुत्रेण सह प्रतापस्य वासस्थानं गतवान्। मम मुखात् अत्यत्रं सर्वं श्रुत्वा प्रतापः उक्तवान्, यदा भवतः पिता प्रत्यागमिष्यति तदा एते दुष्टाः यमसदनस्य अतिथयः भविष्यन्ति इति। सः एतदपि उक्तवान् यत् समुद्रे प्रयाणं कुर्वन् रूपधरः द्वीपस्थेन मया कदाचित् दृष्टः इति कश्चन वृद्धः माम् उक्तवान् इति। ततः अहम् अत्र प्रत्यागतवान्। इतोऽप्यधिकवार्ता कापि नास्ति इति उक्तवान् धीरमतिः। एतत् श्रुत्वा सः अतिथिः पद्ममुखीम् उद्दिश्य, अम्ब, वस्तुस्थितिम् अहं वदामि शृणोतु। भवत्याः पतिः एतावता एव एतं देशम् आगतवान् अस्ति। अत्र यद्यत् प्रवर्तमानम् अस्ति तत्सर्वं जानाति एव सः। एतेषां दुष्टानां संहारं सः एव करिष्यति इति वदति मम अन्तरङ्गम् इति उक्तवान्। श्रीमन्, यदि भवतः वचनम् अवितथं भवेत् तर्हि भवान् यत् याचेत तत् अहं दास्यामि इति उक्तवती पद्ममुखी। एवं ते त्रयः यदा वार्तालापं कुर्वन्तः आसन् तत्काले ते दुष्टाः भवनस्य पुरतः प्राङ्गणे विविधव्यायामेषु निमग्नाः आसन्। केचन भारोन्नयनस्य अभ्यासं कुर्वन्तः आसन्। पुनः केचन शूलायुधस्य प्रयोगस्य अभ्यासं कुर्वन्तः आसन्। अत्रान्तरे सेवकमुख्यः तत्र आगत्य तान् उक्तवान्, आर्याः, भोजनसमयः उपस्थितः अस्ति। कृपया भोजनशालाम् आगच्छन्तु भवन्तः इति। सर्वे झटिति व्यायामादिकं परित्यज्य भोजनशालां गत्वा आसनेषु उपविष्टवन्तः। मृगयाद्वारा प्राप्तानां पशूनां पक्षिणां च मांसेन पाकः सज्जीकृतः आसीत्।
आतृप्तिभोजनं कृतवन्तः ते। तत्काले एव वराहपालकः रूपधरम् उक्तवान्, आवाभ्यां नगरं प्रति गन्तव्यं खलु, उत्तिष्ठतु गच्छाम, एतावता एव विलम्बः जातः स्यात् इति। मार्गे सञ्चारार्थम् एकं दृढं दण्डं गृहीत्वा स्यूतं च स्कन्धे आरोप्य रूपधरः वराहपालकेन सह प्रस्थितवान्। वराहपालकः मार्गदर्शकः इव अग्रे गच्छन् आसीत्। रूपधरः निर्गतिकः भिक्षुकः इव व्यवहरन् दण्डम् अवलम्ब्य वृद्धः इव सञ्चरन् वराहपालकम् अनुसृतवान्। यदा तौ जलपातसमीपं गतवन्तौ तदा अजपालकः कालनामकः अभिमुखम् आगतवान्। सः रूपधरं दृष्ट्वा तिरस्कारमिश्रितेन स्वरेण, अये वराहपालक, भवता सह स्थितः भिक्षुकः अयं कः? प्रजापीडकाः भूभारभूताः ये ते निर्दयं नाशनीयाः। रूपधरगृहवासिनः एव एतेषां दण्डनेन समर्थाः। वराकाः ये ते दैन्यं प्रदर्शयन्तः जनानाम् अनुकम्पं प्राप्नुवन्तः उदरं पोषयन्ति, एतेषां निग्रहीतारः एव न सन्ति, धिक् एतान् इति उक्त्वा रूपधरं बलात् पादेन प्रहृतवान्। एतेन रूपधरस्य कूपः प्रवृद्धः। हस्तस्थेन दण्डेन एतस्य शिरः भञ्जनीयम् इति सकृत् चिन्तितवान् सः, किन्तु तथा कर्तुं एषः न समयः इति स्मरन् सः कोपं कष्टेन निगृह्य मौनम् आश्रितवान्। वराहपालकः अजपालकस्य व्यवहारं दृष्ट्वा आश्चर्यम् अनुभवन्, कीदृशः कालः आगतः येन भवादृशानाम् अपि मदः आगतः। अस्माकं स्वामी यदा आगमिष्यति तदा भवतां मदः अपगमिष्यति। परलोकं गतः कथं वा प्रत्यागच्छेत्? रूपधरः प्रत्यागमिष्यति इति तु भवतां भ्रमः। रूपधरः इव धीरमतिः अपि यदि परलोकं गच्छेत् तर्हि सर्वं सुष्ठु भवेत्। तद्गृहवासिनः महान्तः तं निश्चयेन परलोकं गमिष्यन्ति इति उक्त्वा कालः अजमेषादीन् ध्वनिना प्रेरयन् ततः निर्गतवान्। सः यान् अजान्मेषान् च नयन् आसीत् ते रूपधरगृहवासिनां दुष्टानां भोजनार्थम् एव। तम् अनुसरन्तौ वराहपालकः रूपधरश्च अग्रे गतवन्तौ। रूपधरः गृहं प्राप्य तत् स्वगृहम् एव इति अभिजानन् अपि अजानन् इव व्यवहरन्, एतद् गृहं रूपधरस्य एव स्यात्, एतादृशम् अपूर्वं गृहम् अन्यस्य कस्य भवितुम् अर्हति ऋते रूपधरात्। उत्तमपाकगन्धः तु दूरात् एव आघ्रायते इति उक्तवान्। अये, पाकगन्धविषये चिन्तनम् अनन्तरं भवतु। इदानीम् आवाभ्यां किं करणीयम् इति आदौ चिन्तयतु। भवान् आदौ अन्तः गच्छति उत अहम् अन्तः गच्छामि? एवम् एव तिष्ठावः चेत् कश्चित् आगत्य आवां दूरं प्रेषयेत् इति उक्तवान् वराहपालकः। तौ यदा एवं वार्तालापं कुर्वन्तौ आस्तां तदा पार्श्वस्थभित्तिखण्डनस्य उपरि शयनं कृतवान् कश्चन शुनकः मुखम् उन्मीय कर्णौ उन्नमय्य रूपधरम् अपश्यत्। सः कश्चन मृगयाचतुरः शुनकः, तस्य नाम कान्तिः इति। यदा सः शिशुः आसीत् तदा रूपधरः एव तम् आनीय पोषितवान् आसीत्। तस्य तारुण्यप्राप्तितः पूर्वम् एव रूपधरः युद्धार्थं निर्गतः आसीत्। अनन्तरं कान्तेः पालनपोषणादिविषये कोऽपि विशेषावधानं न दत्तवान् आसीत्। गच्छता कालेन वार्धक्यं प्राप्तवान् सः रोगैः ग्रस्तः सन् इदानीं मरणं प्रतीक्षमाणः आसीत्।
रूपधरम् अभिजानन् सः स्नेहभावं प्रदर्शयन् पुच्छम् अचालयत्, किन्तु तस्य शरीरे शक्तिः न आसीत् इत्यतः सः उत्थातुं न अशक्नोत्। तस्य दुरवस्थां दृष्टवती रूपधरे महती करुणा उत्पन्ना। सः तं प्रीत्या पश्यन् वराहपालकम् उद्दिश्य, दर्शनात् तु भासते यत् एषः उत्तमजातीयः शुनकः इति। किमर्थम् एतादृशी दुरवस्था एतस्य? इदानीम् एषः साहाय्यं किमपि कर्तुम् असमर्थः इत्यतः एषा स्थितिः वा एतस्य? इति पृष्टवान्। स्यात् तथा। एतस्य स्वामी यदा जीवति स्म तदा एतस्य उत्तमस्थितिः आसीत्। मृगायां सदा अग्रगामी भवति स्म एषः एव। स्वामिनः दृष्टिक्षेपात् अपि एषः जीवनस्य सार्थकताम् अनुभवति स्म। इदानीम् एतस्य स्वामी कुत्र कथम् अस्ति इति न ज्ञायते। एषः तु दिनानि गणयन् मरणं प्रतीक्षमाणः तिष्ठति। इति उक्त्वा वराहपालकः प्रासादस्य अन्तः गतवान्। स्वामिनः दर्शनात् पूरिताभिलाषः शुनकः अनन्तरक्षणे एव तृप्त्या प्राणान् अत्यजत्। वराहपालकस्य आगमनं दूरात् एव ज्ञात्वा धीरमतिः शिरश्चालनेन आगच्छतु इत्येतं भावं सूचितवान्। सः अग्रे गत्वा धीरमतेः पुरतः उपविष्टवान्। रूपधरः तु दण्डस्य अवलम्बनेन मन्दगत्या चलन् अन्तः आगत्य द्वारस्य पार्श्वे उपविष्टवान्। धीरमतिः पार्श्वस्थां रोटिकां व्यञ्जनं च वराहपालकाय दत्त्वा, एतत् सर्वं तस्मै ददातु। यथा मत्तः तथा अन्येभ्यः अपि आहारं प्राप्नोतु सः इति उक्तवान्। रूपधरः वराहपालकात् रोटिकां व्यजनं च प्राप्य, देवः स्वामिनं दीर्घायुमन्तं करोतु, स्वामिनः सर्वाः अपेक्षाः पूरिताः भवन्तु इति आशीर्वादं कृतवान्। ततः सः तत्र प्राप्तम् आहारं भुक्त्वा भोजनशालां गत्वा पङ्क्तौ उपविष्टवन्तानां दुष्टानां पुरतः स्थित्वा एकैकम् अपि आहारं याचितवान्। अनुवर्तते